अफगानिस्ताने तालिबान सर्वकारस्य संघटनाय प्रयासाः तीव्रीभूताः। तालिबाने पंजशीर उपत्यकायां नियन्त्रणस्य प्रयासाः। अमरुल्लाह सालेह इत्यमुना तालिबानस्य वक्तव्यानि निरस्तीकृतानि। प्रधानमन्त्री नरेन्द्र मोदी अबुधाब्याः युवराजेन समं गतदिने वार्तां कृतवान्। दूरभाषमाध्यमेन कृते संवादे उभौ नेतारौ भारत संयुक्तारबामीरातस्य च मध्ये व्यापक रणनीतिक सहभागितायाः प्रगतेः सकारात्मकम् आकलनं कृतवन्तौ। विदेशमन्त्री डॉक्टर एस जयशंकरः स्वीयं विदेशयात्रान्तर्गतं गतदिने स्लोवेनियायाः राष्ट्रपतिना प्रधानमन्त्रिणा विदेशमन्त्रिणा च सह मन्त्रणां कृतवान्। यात्रायाः अन्तिमे चरणे विदेशमन्त्री अद्य डेन्मार्क देशस्य यात्रां करिष्यति। टोक्यो पैरालम्पिक स्पर्धासु बैडमिंटन क्रीडकः प्रमोद भगतः निर्णयात्मकं चक्रं प्राविशत्। पुरुषैकलवर्गे उपनिर्णयात्मक स्पर्धायां जापानदेशीय क्रीडकं पराजितवान्। सममेव लक्ष्य वेध स्पर्धायां सिंहराज अधनयाः स्पर्धा अद्य। भारत इंग्लैंडयोः मध्ये क्रीड्यमानायाः चतुर्थ निकष स्पर्धायाः द्वितीय दिवसस्य क्रीडा समाप्तिं यावत् केएल राहुलस्य रोहित शर्मणः च क्रीडा प्रदर्शन साहाय्येन द्वितीय पर्याये भारतेन 43 धावनाङ्काः अर्जिताः। अभिवादये, अहमस्मि लता। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः। अफगानिस्ताने तालिबान सर्वकार विरचनं निध्याय प्रयासाः तीव्रीभूताः। तालिबाने पंजशीर उपत्यकायां नियन्त्रण प्रयासाः। अमरुल्लाह सालेहेन तालिबानस्य वक्तव्यानि निरस्तीकृतानि। मुल्ला अब्दुल गनी बरादस्य नेतृत्वे तालिबानस्य शीर्ष धार्मिक नेतुः हेबतुल्लाह अखुन्दजादायाः मार्गदर्शने नूतन सर्वकारस्य विरचनस्य संभावना अस्ति। प्रधानमन्त्री नरेन्द्र मोदी अबुधाब्याः युवराजेन शेख मोहम्मद बिन जायद अल नाह्यान इत्यनेन समं गतदिने वार्तां कृतवान्। दूरभाषमाध्यमेन कृते संवादे उभौ नेतारौ भारत संयुक्तारबामीरातस्य च मध्ये व्यापक रणनीतिक सहभागितायाः अन्तर्गतं विभिन्नेषु क्षेत्रेषु द्विपक्षीय सहयोगे प्रवर्तमान प्रगतेः सकारात्मकम् आकलनं कृतवन्तौ। प्रधानमन्त्री मोदी कोविड महामार्याः काले भारतीय समुदायस्य कृते संयुक्तारब अमीरातेन कृतस्य समर्थनस्य प्रशंसां कृतवान्। सममेव तेन दुबई नगरे अक्टूबर 1 दिनाङ्कतः आयोक्ष्यमाणं एक्स्पो 2020 कार्यक्रमम् उद्दिश्य शुभकामनाः अपि प्रदत्ताः। द्वौ नेतारौ आतंकवादम् उग्रवादं च विरुध्य सम्मिल्य रणनीति निर्माणे सहमतिं प्रकटितवन्तौ। क्षेत्रीय प्रकरणेषु अपि चर्चां कृतवन्तौ। नेतारौ उक्तवन्तौ यत् जगति आतंकवादस्य उग्रवादस्य च आचरणाय कथमपि स्थानं नास्ति। एतस्य उन्मूलनाय दृढतया अन्ताराष्ट्रिय समुदायेन समं मिलित्वा कार्याचरणे नेतृभ्यां बलं प्रदत्तम्। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य प्रभृति डेन्मार्कस्य द्विदिवसीय यात्रायां प्रस्थास्यति। डॉक्टर जयशंकरः डेन्मार्कस्य विदेशमन्त्रिणा जेप्पे कोफोडेन् इत्यनेन सह भारत डेन्मार्क संयुक्तायोगस्य अन्तर्गतं चतुर्थोपवेशनस्य अध्यक्षतां करिष्यति। उपवेशने ग्रीन स्ट्रेटेजिक सहभागितान्तर्गतं द्विपक्षीय सहयोगस्य व्यापक समीक्षा करिष्यति। विदेशमन्त्री डॉक्टर एस जयशंकरः स्वीयं विदेशयात्रान्तर्गतं गतदिने स्लोवेनियायाः राष्ट्रपतिना प्रधानमन्त्रिणा विदेशमन्त्रिणा च सह मन्त्रणां कृतवान्। राष्ट्रपतिना सह मन्त्रणायाम् उभयोः देशयोः मध्ये यूरोपीय संघं भारतीय समाह्वानं च समेत्य नैकेषु विषयेषु महत्वपूर्णा चर्चा जाता।
अनन्तरम् असौ स्लोवेनियायाः प्रधानमन्त्रिणम् अपि मिलितवान्। उभयोः मध्ये द्विपक्षीयसम्बन्धानां सुदृढीकरणे विस्तरेण च चर्चा अभूत्। विदेशमन्त्री राष्ट्रियसभाप्रमुखेन सह अपि पारस्परिकसम्बन्धानां सुदृढीकरणस्य उपायेषु चर्चां कृतवान्। विदेशराज्यमन्त्री मीनाक्षी लेखी अद्य प्रभृति कोलम्बिया न्यूयॉर्क देशयोः 6 दिवसीय यात्रायै प्रस्थास्यति। विदेशराज्यमन्त्रिरूपे तस्याः इयं प्रथमा विदेशयात्रा भविष्यति। अस्य मासस्य 4 दिनाङ्कात् 6 दिनाङ्कपर्यन्तं कोलम्बिया यात्रावधौ मीनाक्षी लेखी कोलम्बिया देशस्य शीर्षनेतृत्वेण सह मेलनं करिष्यति। सममेव उपराष्ट्रपतिना विदेशमन्त्रिणा च सह द्विपक्षीयवार्तायां पारस्परिकहितानां क्षेत्रीयेषु अन्ताराष्ट्रियप्रकरणेषु चापि चर्चां करिष्यति। कोलम्बिया लैटिन अमेरिकायां भारतस्य महत्वपूर्णः सहभागिदेशः अस्ति। विदेशमन्त्रालयेन विज्ञापितं यत् श्रीमत्याः लेख्याः इयं कोलम्बिया यात्रा द्विपक्षीयसम्बन्धेषु प्रगतिसमीक्षायै महत्वपूर्णसहभागित्वस्य विस्ताराय सुदृढीकरणाय च अवसरं प्रदास्यति। प्रधानमन्त्री नरेन्द्र मोदी रूसस्य व्लादिवोस्तोके आर्थिकमञ्चस्य 6ठं पूर्णसत्रं सम्बोधितवान्। दृश्यश्रव्यतन्त्रमाध्यमेन आयोजिते तत्र उपवेशने प्रधानमन्त्री सुदूरपूर्वक्षेत्रस्य विकासाय रूसस्य राष्ट्रपतेः दृष्टिं प्रशंसितवान्। उभयोः देशयोः मित्रताविषये प्रधानमन्त्री उक्तवान् यत् एतेन नूतनक्षेत्रेषु सहायतायाः अवसराः वर्धिष्यन्ते। The friendship between India and Russia has stood the test of time. Most recently, it was seen in our robust cooperation during the COVID-19 pandemic, including in the area of vaccines. The pandemic has highlighted the importance of the health and pharma sectors in our bilateral cooperation. Energy is another major pillar of our strategic partnership. India-Russia energy partnership can help bring stability to the global energy market. श्री मोदी उक्तवान् यत् द्वौ अपि देशौ अनेकासु परियोजनासु मिलित्वा कार्यं कुरुतः। सः उक्तवान् यत् राष्ट्रपतेः पुतिनस्य नेतृत्वे सामरिकसहभागिता सततं दृढा भवति। अवधेयमस्ति यत् महामार्याः प्रकोपकाले अपि भारतीयं प्रतिनिधिमण्डलं भारत-रूसयोः वार्तायां भागं गृह्णाति। India has a talented and dedicated workforce, while the Far East is rich in resources. So, there is a tremendous scope for Indian workforce to contribute to the development of the Russian Far East. The Far Eastern Federal University, which is where this forum is being held, is home to a growing number of students from India. आज़ादी का अमृत महोत्सव इति कार्यक्रमस्य अन्तर्गतं नवम्बर मासे R&D मेलकस्य आयोजनं भविष्यति। देशस्य सर्वाणि प्रविधिसंस्थानानि मिलित्वा एतस्य मेलकस्य आयोजनं करिष्यन्ति। सर्वेषां प्रविधिसंस्थानानां प्रमुखैः समम् आयोजितम् उपवेशनस्य अनन्तरं केन्द्रीयशिक्षामन्त्री धर्मेन्द्रप्रधानः मेलकस्य आयोजनविषये सूचितवान्। सः उक्तवान् यत् नूतनराष्ट्रियशिक्षानीतौ शोधाय नवाचाराय च महत्त्वपूर्णं स्थानं दत्तम् अस्ति। एतादृशानां मेलकानाम् आयोजनेन नवाचारक्षेत्रम् अतोपि अधिकम् उन्नतं, नागरिकाणां च जीवनं सरलं भविष्यति। 23 IITs are coming together to have a R&D Mela in the mid of the November. This will create a new framework. The IITs will create a priority R&D
initiative to create ease of living for our citizen. IIT is a global brand today. I am confident this R&D Mela, R&D fair, lot of innovations will come up, lot of new project will come up, and this Mela will give emphasis to connect with Indian industries. राष्ट्रव्यापी सूच्यौषधाभियानान्तर्गतं देशे साम्प्रतं यावत् 65,67,कोटितः अपि अधिकानि कोरोना सूच्यौषधानि वितरितानि। केन्द्रीय स्वास्थ्य मन्त्रालयेन विज्ञापितं यत् प्रायशः 52 कोटिजनेभ्यः सूच्यौषधस्य प्रथमा मात्रा, 15 कोटिजनेभ्यश्च द्वितीयां मात्रां प्रदत्तवन्तः। मन्त्रालयानुसारि गतदिने 88,150,00,000 कोरोना सूच्यौषधानि प्रदत्तानि। टोक्यो पैरालम्पिक्स स्पर्धासु बैडमिंटन क्रीडकः प्रमोद भगतः निर्णयात्मकं चक्रं प्राविशत्। पुरुषैकलवर्गे उपनिर्णयात्मक स्पर्धायां जापानदेशीय क्रीडकं पराजितवान्। सममेव लक्ष्यवेध स्पर्धायां सिंहराज अधनयाः स्पर्धा अद्य भविष्यति। उपनिर्णयात्मक स्पर्धायां प्रथमे चरणे प्रमोदः 21-11 इति अन्तरालेन अग्रीभूतः। सममेव द्वितीय चरणे 21-16 इति अन्तरालेन अग्रीभूय स्पर्धायां विजितवान्। भारत इंग्लैंडयोः मध्ये क्रीड्यमानायाः चतुर्थ निकष स्पर्धायाः द्वितीय दिवसस्य क्रीडायाः समाप्तिं यावत् भारतेन 43 धावनाङ्काः अर्जिताः। केएल राहुलस्य रोहित शर्मणः च क्रीडाप्रदर्शनस्य साहाय्येन द्वितीयपर्याये भारतेन एषा उपलब्धिः प्राप्ता। इंग्लैंड दलेन प्रथमपर्याये 90+200 धावनाङ्काः अर्जिताः आसन्। सद्य एव उस्मानिया विश्वविद्यालये आचार्यस्य प्रोफेसर चौडोरी उपेन्द्ररावस्य महाकवि माघुनि उपमलु अर्थात् महाकविर्माघस्य उपमाः इत्याख्यस्य ग्रन्थस्य लोकार्पणम् अभवत्। अस्य पुस्तकस्य लोकार्पणं केन्द्र संस्कृति पर्यटन पूर्वोत्तर राज्यानां च मन्त्री जी किशन रेड्डी वर्यः, हैदराबाद केन्द्रीय विश्वविद्यालयस्य कुलाधिपतिः न्यायाधीशः च श्री एल नरसिम्हा रेड्डी वर्यः विहितवन्तौ। प्रियाः दर्शकाः, वैश्विक सूचना ज्ञान विज्ञान संवलितस्य वार्तावली कार्यक्रमस्य प्रसारणम् अद्य सायं 6 वादने भविष्यति। अस्य च पुनः प्रसारणं श्वः रविवासरे प्रातः 7:30 वादने भविष्यति। प्रार्थिनां यः स गुरुर्निगद्यते। वंदे बोधमयं नित्यं गुरुं शंकररूपिणं यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते। न्याये व्रजन्तु बाला यूयं हि दर्शयध्वं देशोऽयं योष्मकीनो नेतारशो हि यूयम्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।